वीरः हनूमान् रामराज्ये हनूमतः कृत्यानि। अयोध्यायां श्रीरामस्य पट्टाभिषेकः महता वैभवेन सम्पन्नः। अनन्तरं रामः स्वयं शासननिर्वहणकार्ये उद्युक्तः जातः। प्रजोपयोगीनि बहूनि कार्याणि करणीयानि इति सङ्कल्प्य कदाचित् सः मन्त्रिणं सुमन्त्रम् आहूय स्वस्य अपेक्षां निवेद्य तदर्थं प्रभूतं धनम् आवश्यकम्। इदानीं कोषागारे कियत् धनं स्यात् इति पृष्टवान्। प्रभो, धनागारं रिक्तप्रायम् अस्ति, यतः गतेषु 14 वर्षेषु जनाः करं न दत्तवन्तः एव इति निवेदितवान् सुमन्त्रः। एवं तर्हि काले काले वृष्टिः न आगता स्यात्, प्रजाः सर्वाः क्षामादिभिः नितरां पीडिताः स्युः, एवं ननु इति मन्त्रिणं पृष्टवान् श्रीरामः। सुमन्त्रः क्षणकालं मौनं स्थितवान्। वस्तुस्थितिः वक्तव्या वा न वा इति किञ्चित्कालं चिन्तितवान् सः। अनन्तरं शिरः अवनमय्य सः उक्तवान्, प्रभो, देशे क्षामादिकं न आसीत् एव। देशः सस्यश्यामलः अस्ति। धनिकाः वणिजः करं न दत्तवन्तः, कृषिकाः अपि करं न दत्तवन्तः, अन्ये धनिकाः अपि न दत्तवन्तः। करस्य अनागमनतः कोषागारं न पूर्णम् इत्यत्र किम् आश्चर्यम् इति। किमर्थम् एवं जातम्? भरतः किं करोति स्म इति लघुकोपमिश्रितेन स्वरेण पृष्टवान् रामः। प्रभो, भरतार्येण राज्यपालनविषये कदापि चिन्तनं न कृतम् एव। भवतः पादुके पूजयन् सः दिनानि यापयति स्म। भरतार्यस्य सरलतायाः दुरुपयोगः स्वीकृतः बहुभिः। ते भरतस्य पुरतः भवन्नाम संकीर्तनं कृत्वा उपायनम् अपि प्राप्तवन्तः। यदा अस्माभिः करसङ्ग्रहविषयः स्मारितः तदा भरतार्येण उक्तं, ये करं न दत्तवन्तः तान् मा पीडयन्तु भवन्तः। ते सर्वे मम अग्रजस्य भक्ताः। रामभक्तानां पीडनम् अहं सर्वथा न सहे इति। अतः प्रभोः आज्ञायाः उल्लङ्घनं कर्तुम् अशक्नुवन्तः वयम् अपि मौनं स्थितवन्तः इति वस्तुस्थितिं निवेदितवान् सुमन्त्रः। वस्तुस्थितिः सम्यक् अवगता रामेण। एवं तर्हि इतः परं राज्यभारनिर्वहणं कथम् इति यावत् रामः चिन्तयन् आसीत् तावता लक्ष्मणः तत्र आगतः। सुमन्त्रः कोषागारस्य रिक्ततां, रामस्य चिन्तां च लक्ष्मणं विस्तरेण निवेदितवान्। लक्ष्मणः क्षणकालम् आलोच्य, एवं तर्हि एतद्विषये एवं कर्तुं शक्यते। यैः अद्यावधि करः न दत्तः ते कूष्माण्डनिमित्तं सुवर्णम् अर्पयेयुः इति वार्ता समग्रे राज्ये सडिण्डिमघोषं प्रसारणीया। एतस्मात् क्रमात् कस्यापि अन्याय्यं यथा न भवेत् तथा व्यवस्थां तु अहं करिष्यामि इति। रामः तं प्रस्तावम् अङ्गीकृतवान्। तस्मिन् एव दिने समग्रे राज्ये वार्ता सडिण्डिमघोषं प्रसारिता। लक्ष्मणः जानाति स्म यत् यैः 14 वर्षाणि यावत् करः न दत्तः ते कूष्माण्डमितं किम् भाण्डमितं सुवर्णं दातुम् अपि मनसा सिद्धाः सन्ति इति। तथापि वस्तुस्थितिं प्रत्यक्षं ज्ञातुम् इच्छन् सः हनूमन्तम् आहूय उक्तवान्, भवान् जनानां मध्ये रहसि सञ्चरन् राजाज्ञाविषये जनाः किं वदन्तः सन्ति इति ज्ञात्वा आगच्छतु इति। हनूमान् सूक्ष्मरूपं धृत्वा प्रजानां मध्ये सञ्चरन् तासां वार्तालापं श्रुतवान्। अनन्तरं प्रतिगत्य लक्ष्मणम् उक्तवान्, कूष्माण्डपरिमितस्य सुवर्णस्य दाने कस्यापि विमतिः नास्ति। जनाः वदन्ति यत् भरतः इव रामः अपि
अतिसरलः जनः इति। वस्तुतः तु 14 वर्षाणि यावत् करः न दत्तः इत्यतः भाण्डमितं सुवर्णं दातव्यम्। किन्तु प्रभुः रामः कूष्माण्डमितसुवर्णमात्रम् अस्मत्तः इच्छति इति ते वदन्तः सन्ति इति। एतत् श्रुत्वा लक्ष्मणः चिन्तितवान्, प्रजासु सर्वे धनिकाः न स्युः, अतः केचन कूष्माण्डमितं सुवर्णं दातुं कदाचित् न शक्नुयुः। तादृशाः यथा पीडिताः न भवेयुः तथा व्यवस्था करणीया इति। एतद्विषये सः हनुमता सह समालोचनं कृतवान्। अनन्तरं तौ किञ्चित् उपायं निश्चित्य अयोध्याम् एव स्थितं धर्मदेवतायाः आलयं गतवन्तौ। धर्मदेवतां सर्वं निवेद्य तस्याः साहाय्यं प्रार्थितवन्तौ। धर्मदेवता तयोः प्रार्थनाम् अङ्गीकृतवती। ततः अग्रे किं करणीयम् इति निश्चित्य तौ ततः निर्गतवन्तौ। तावता सूर्यास्तः जातः आसीत्। अनन्तरदिने सूर्योदयसमये राजभवनस्य अङ्गणे महती तुला स्थापिता। तुलायाः एकस्मिन् भागे एकं कूष्माण्डं स्थापितम्। जनाः सुवर्णग्रन्थिं गृहीत्वा एकैकशः तत्र आगताः। तेषु प्रथमः आत्मना आनीतं सुवर्णं तुलायाः अपरभागे स्थापितवान्। किन्तु तेन तुलायाः कूष्माण्डयुक्तः भागः उपरि न आगतः। सः जनः आश्चर्यम् अनुभवन् गृहं गत्वा प्रभूतं सुवर्णम् आनीतवान्। सर्वं तुलायां स्थापितवान्। तदा तुलायाः भागद्वयम् अपि समानतया स्थितम्। एतत् दृष्ट्वा अन्ये सर्वे अपि गृहं गत्वा पुनरपि सुवर्णम् आनीतवन्तः। पङ्क्तिशः आगत्य सुवर्णं समर्पितवन्तः। एतत् सर्वं दृष्ट्वा कश्चन दरिद्रः कृषिकः भीतिम् अनुभवन् एव आत्मना आनीतम् अल्पं सुवर्णं तुलायां स्थापितवान्। किन्तु आश्चर्यं नाम तावता एव तत् सुवर्णं कूष्माण्डसमभारतां प्राप्नोत्। एवं तुला न्यायमार्गानुयायिनां सज्जनानां निर्धनानां च विषये एकविधं व्यवहारं करोति चेत् धनिकानां कपटिनां च विषये अन्यविधम् एव व्यवहारं करोति स्म। अल्पे एव काले जनैः अवगतं यत् एषा विशिष्टा तुला तत्तस्य योग्यतायाः अनुगुणं व्यवहरति इति। अतः ते प्रामाणिकबुद्ध्या यावत् वास्तविकतया दातव्यं तावत् आनीय तुलायां स्थापितवन्तः। एवं सर्वेभ्यः करः सङ्गृहीतः। धनागारं पूर्णं जातम्। अङ्गणे करसमर्पणस्थले प्रवृत्तं सर्वं स्वयं दृष्ट्वा रामः आश्चर्यचकितः। आतङ्कं प्राप्तवान् सः लक्ष्मणं मन्त्रिणं सुमन्त्रं च मन्त्रालोचनमन्दिरं प्रति नीतवान्। सूक्ष्मरूपेण तान् अनुसरन् हनुमान् अपि मन्त्रालोचनमन्दिरं प्रविष्टवान्। लक्ष्मण, कूष्माण्डस्य भारः कियान् भवेत्? कदाचित् महाभारतमिततया दृश्यते स्म खलु? अन्यच्च कूष्माण्डम् एकैकस्य विषये एकैकं भारं प्रदर्शयति स्म। कथम् एतत्? अत्याशया भवद्भिः प्रजाः वञ्चिताः वा? कः एषः व्यवहारः भवताम्? इति कोपमिश्रितस्वरेण पृष्टवान् राजा श्रीरामः। तदा लक्ष्मणः विनयेन निवेदितवान्, अस्माभिः कापि वञ्चना न कृता। धर्मदेवतायाः सूचनायाः अनुगुणं व्यवहृतम्। कः योग्यं करं दत्तवान्, कः वञ्चनां कृतवान् इत्यादिकं धर्मदेवता जानाति स्म। अतः यदा कश्चित् तुलासमीपम् आगच्छति तदा धर्मदेवता तेन कियत् सुवर्णं दातव्यम् इति निर्णयति स्म। हनुमान् तुलायाः उपरि सूचिकायाः पार्श्वे सूक्ष्मरूपेण उपविष्टवान् आसीत्।
धर्मदेवतायाः सूचनायाः अनुगुणं सः सूचीं वामतः दक्षिणतः वा नुदति स्म। धर्मदेवतायाः वचनं हनुमान् केवलं श्रोतुं शक्नोति स्म, नान्ये। आरम्भे केचन करदाने वञ्चनां कर्तुं प्रयत्नं कृतवन्तः, किन्तु तुला तद्योग्यतानुगुणं सुवर्णम् इच्छति इति यदा ज्ञातं, तदा सर्वे वास्तविकतया यावत् दातव्यं तावत् एव आनीय अर्पितवन्तः। अतः सर्वं सम्यक् जातम्। धर्मदेवतायाः मार्गदर्शनं हनुमतः साहाय्यं च अत्र अपूर्वम् आसीत् इति उक्तवान् लक्ष्मणः। यावत् रामः किमपि वक्तुम् उद्युक्तः तावता धर्मदेवतायाः वाणी श्रुता। धर्मैकपक्षपातिन् राम लक्ष्मणः यत् वदति तत् सत्यम् एव इति। तदा हनुमान् सूक्ष्मरूपं परित्यज्य वास्तविकरूपेण रामस्य पुरतः आगत्य रामं साष्टाङ्गं नमस्कृतवान्। रामः हनुमतः कृत्यं श्लाघितवान्। इतः केषाञ्चित् दिनानाम् अनन्तरं रामः निश्चितवान् यत् कोसलवासिनां सर्वेषां निमित्तं विशेषभोजनकार्यक्रमः व्यवस्थापनीयः इति। एतदर्थम् अपेक्षितानां वस्तूनाम् आनयने, विशालस्य वितानस्य निर्माणे, इतरकार्येषु च हनुमान् एव नायकत्वं निरूढवान्। एतदर्थम् अहोरात्रं कार्यं करोति स्म सः। हनुमतः परिश्रमं सीता लक्षितवती। पुत्रे इव हनुमति वात्सल्यं सीतायाः। यतः लङ्कायां तस्याः स्थितिं ज्ञात्वा आगतवान् हनुमान् एव खलु। अतः सीता हनुमन्तं समीपम् आहूय उक्तवती, आञ्जनेय, भवान् अहोरात्रं कार्यं कुर्वन् अस्ति। भोजनसमयः इदानीम् आसन्नः अस्ति। अतिथीनां सत्कारे कोऽपि लोपः यथा न भवेत् तथा भवता एव द्रष्टव्यं खलु। अतः प्रथमं भवान् भोजनं करोति चेत् वरम् इति। एतत् वचनम् अङ्गीकुर्वन् हनुमान् सीताम् अनुसरन् पाकशालां गतवान्। सीता पत्रं प्रसार्य स्वयं परिवेषणम् आरब्धवती। सा यद्यत् परिवेशयति तत् सर्वं खादति हनुमान्। एवं किञ्चित् कालं प्रवृत्तम्। सीता यावत् आनीय परिवेशयति तावदपि खादति हनुमान्। सहस्राधिकजनानां निमित्तं सज्जीकृतानि अन्नपायसादीनि सर्वाणि आनीय परिवेशितवती सीता। तथापि हनुमान् तु न तृप्तः। एतत् सर्वं दृष्ट्वा आश्चर्यम् अनुभवन्ती सीता धावन्ती रामसमीपं गत्वा प्रवृत्तं सर्वं निवेदितवती। तदा रामः हसन्, हनुमान् कः इति न जानाति वा भवती? परशिवस्य अंशात् जातः सः। अतः सः तृप्तः यथा भवेत् तथा भवत्या एव कोऽपि उपायः चिन्तनीयः। अत्र अहं किमपि कर्तुं न शक्नोमि इति सीतादेवीम् उक्तवान्। सीता पाकशालां प्रत्यागत्य हनुमतः पृष्ठतः स्थित्वा, परमेश्वर, भवान् कः इति इदानीं ज्ञातं मया। एतावतः अनन्तरम् अपि भवान् तृप्तिं न प्राप्नोति चेत् अस्माकं गौरवं धूलिसात् भविष्यति इति उक्त्वा पञ्चाक्षरी मन्त्रं त्रिवारं जपितवती। अनन्तरक्षणे एव तृप्तस्य हनूमतः मुखात् उद्गिरणस्वरः निर्गतः। सीता तस्य पुरतः स्थित्वा पृष्टवती, किं वत्स, पुनः किञ्चित् परिवेशयामि वा इति। मास्तु अम्ब, उदरं पूर्णं, तृप्तः अहम् इति उक्त्वा हनुमान् पाकशालातः निर्गतवान्। अनन्तरं सीता अन्नपूर्णादेव्याः ध्यानं कृतवती। सन्तुष्टा अन्नपूर्णादेवी रिक्तानि पात्राणि विविधैः पाकपदार्थैः पूरितवती। पौराणां वानराणां च निमित्तं भोजनं परिविष्टम्। सर्वे पङ्क्तिशः उपविश्य भोजनम् आरब्धवन्तः।
वानराणां पङ्क्तेः अन्ते उपविष्टः कश्चन लघुवानरः आमलकनिर्मितम् अवलेहम् आश्चर्येण दृष्टवान्। अनन्तरम् अङ्गुल्या एकस्य आमलकस्य नोदनं कृतवान्। तदा तस्य अन्तः स्थितं गोलाकारकं बीजम् उपरि उद्गतम्। तदा लघुवानरः तत् बीजं पश्यन्, अये, यथा भवान् तथा अहम् अपि उत्प्लवनं जानामि। पश्यतु तावत् मम सामर्थ्यमपि इति उक्त्वा उत्प्लवनं कृतवान्। एतं दृष्ट्वा पार्श्वस्थः अपरः वानरः अपि उत्प्लवनं कृतवान्। तदा तत्पार्श्वस्थः अपि तथैव कृतवान्। एवं वानराः स्पर्धाभावने एकैकशः उत्प्लवनं कृतवन्तः। अङ्गदः, नीलः, सुग्रीवश्चापि उत्प्लवनं कृतवन्तः। रामस्य आज्ञा एवं स्यात् इति चिन्तयन् हनुमान् अपि किञ्चित् उत्प्लुत्य उपविष्टवान्। वानराणाम् एतादृशीं प्रवृत्तिं दृष्ट्वा रामः तत्र आगत्य हनुमन्तं पृष्टवान्। सर्वे उपर्युपरि उत्प्लवनं कृतवन्तः, किन्तु भवान् किञ्चिदेव उत्प्लवनं कृतवान्, किमर्थम् एवम् इति। प्रभो, एते सर्वे वानराः महावीराः, वीराधिवीराः वा। अहं तु अल्पः इति विनयेन उक्तवान् हनुमान्। तदा जाम्बवान् तत्र आगत्य उक्तवान्, अन्येन ज्ञापितं चेदेव हनूमता स्वशक्तिसामर्थ्यादिकं स्मर्यते, नान्यथा इति। रामः एकं श्वेतकमलं हनूमते दत्त्वा, अस्माकं वंशस्य मूलपुरुषः सूर्यः, वयं सर्वे सूर्यवंशीयाः, सूर्यदेवः श्वेतपद्मधरः इति ख्यातः अस्ति। तस्मै एतत् श्वेतकमलं दातव्यम्। तथा दातुं समर्थः भवान् एकः एव इति उक्तवान्। हनुमान् यथा प्रभोः आज्ञा इति उक्त्वा श्वेतकमलं स्वीकृत्य बलात् उत्प्लवनेन आकाशमार्गम् आश्रित्य सूर्यसमीपं गत्वा सूर्यस्य रथं हस्तेन गृहीत्वा, गुरुदेव, एतत् पुष्पं रघुकुलतिलकः रामः भवते समर्पितवान् अस्ति इति उक्त्वा श्वेतकमलं सूर्यस्य पादयोः समीपे स्थापितवान्। सूर्यः हनूमन्तं चिरञ्जीवतु इति आशिषा अनुगृह्य स्वहस्ते स्थितम् एकं श्वेतकमलं हनूमते दत्त्वा, एतत् रामाय ददातु। एतस्य प्रभावतः रामस्य शासने देशे सुभिक्षं भविष्यति इति उक्तवान्। सूर्येण यत् श्वेतपद्मं दत्तं तत् अतिविशिष्टं, तत् कदापि म्लानं न भवति। तत् यत्र तिष्ठति तत्र काले काले वृष्टिः, सस्यसमृद्धिः च भविष्यति। प्रजाः केनचित् व्याधिना अपि पीडिताः न भवन्ति। हनुमान् सूर्यस्य अनुज्ञां प्राप्य श्वेतपद्मं गृहीत्वा प्रस्थाय अयोध्याम् आगत्य रामाय तत् पद्मं दत्तवान्। रामः महता आनन्देन हनूमन्तम् आलिङ्गितवान्। हनुमान् रामं सीतां चापि भक्त्या नमस्कृतवान्। सीता, वत्स आञ्जनेय, असाध्यकार्यकारिणि, चिरञ्जीवी भवतु भवान् इति आशिषा अनुगृहीतवती। अनुवर्तते।